ह्रींकारमेव तव नामतदेवरूपम् ह्रीं कारमेव तव नामतदेवरूपम् त्वन्नाम दुर्लभमिहत्रिपुरे गृणन्ति त्वन्नाम दुर्लभमिहत्रिपुरे गृणन्ति त्व तेजसा परिणतं वियदाधिभूतं त्वत्तेजसा परिणतं वियदादिभूतं सौख्यं तनोति सरसीरुहसं भवादेः सौख्यं तनोति सरसीरुहसं भवादेः ्रीङ्कारमेव तव नाम रूपम् त्वन्नाम दुर्लभमिहत्रिपुरे गृणन्ति ह्रीङ्कारमेव तव नाम रूपम् त्वन्नाम दुर्लभमिहत्रिपुरे गृणन्ति त्वत्तेजसा परिणतं वियदादिभूतम् सौख्यं तनोति सरसीरुहसं भवादेः त्वत्तेजसा परिणतं वियदादिभूतं सौख्यं तनोति सरसीरुहसं भवादेः ह्रीङ्गारमेव तव नामदेवरूपम् त्वन्नामदुर्लभमिह त्रिपुरे गृणन्ति त्वत्तेजसा परिणतम् वियदाधिभूतम् सौख्यम् दनोति सरसीरुहसं भवादे। ह्रीन्कारत्रय सम्पुटेन महता मन्त्रेण सन्दीपितं ह्रीङ्कारत्रय सम्पुटेन महता मन्त्रेण सन्दीपितं स्तोत्रं यः प्रतिवासरं तव पुरो मातर्जपेन्मन्त्रवित् स्तोत्रं यः प्रतिवासरं तव पुरो मातर्जपेन्मन्त्रवित् तस्य क्षोणिभुजो भवन्ति वशगा लक्ष्मीश्चिरस्थायिनी तस्य क्षोणिभुजो भवन्ति वशगा लक्ष्मीश्चिरस्थायिनी वाणी निर्मलसूक्तिभारभरिता जागर्ति दीर्घं वयः वाणी निर्मलसूक्तिभारभरिता जागर्ति दीर्घं वयः ह्रीङ्कारत्रय सम्पुटेन महता मन्त्रेण सन्दीपितं स्तोत्रं यः प्रतिवासरं तव पुरो मातर्जपेन्मन्त्रवित् ह्रीङ्कारत्रय सम्पुटेन महता मन्त्रेण सन्दीपितम् स्तोत्रं यः प्रतिवासरं तव पुरो मातर्जपेन्मन्त्रवित् तस्य क्षोणिभुजो भवन्ति वशगा लक्ष्मीश्चिरस्थायिनी वाणी निर्मलसूक्तिभारभरिता जागर्ति दीर्घं वयः तस्य क्षोणिभुजो भवन्ति वशगा लक्ष्मीश्चिरस्थायिनी वाणी निर्मलसूक्तिभारभरिता जागर्ति दीर्घं वयः ह्रीङ्कारत्रय महता मन्त्रेण सन्दीपितम् स्तोत्रं यः प्रतिवासरं तव पुरो मातर्जपेन्मन्त्रवित तस्य क्षोणिभुजो भवन्ति वशगा लक्ष्मीश्चिरस्थायिनी वाणी निर्मलसूक्तिभारभरिता जागर्ति दीर्घं वयः इति श्रीशङ्करभगवत् पूज्यपादविरचितः कल्याणवृष्टिस्तवः